भगवते वासुदेवाय। श्रीशुक उवाच ततः प्राचेतसोऽसि ज्ञामनुनीतः स्वयंभुवा षष्ठिं सञ्जनयामास दुहितृः पितृवत्सलाः। दशधर्माय कायेन्दोर्द्विषट्त्रिणवदत्तवान् भूताङ्गिरः कृशाश्वेभ्यो द्वे द्वे तार्क्ष्याय चापराः। नामधेयान्यमूषान्तं सापत्यानाञ्च मे शृणु यासां प्रसूतिप्रसवैर्लोकापूरितास्त्रयः। भानुर्लम्बाककुब्जामिर्विश्वासाध्यामरुत्वती वसुर्मुहूर्ता संकल्पा धर्मपत्न्यः सुतान् शृणु। भानोऽस्तु देवर्षभ इन्द्रसेनस्ततो नृप विद्योत आसील्लम्बायास्ततश्च स्तनजित्नवः। ककुभः सङ्कटस्तस्य कीकटस्तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गो नन्दिस्ततोऽभवत्। विश्वे देवास्तु विश्वाया प्रजांस्तान् प्रचक्षते साध्यो गणस्तु साध्याया अर्थसिद्धिस्तु तत्सुतः। मरुत्वांश्च जयन्तश्च मरुत्वत्यां बभूवतुः जयन्तो वासुदेवांश उपेन्द्र इति यं विदुः। मुहूर्तिका देवगणा मुहूर्तायाश्च जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजम्। संकल्पायाश्च संकल्पः कामः संकल्पजः स्मृतः। वसवोऽष्टौ वसोः पुत्रास्तेषां नामानि मे शृणु। द्रोणः प्राणो ध्रुवोऽर्कोऽग्निर्दोषो वसुर्विभावसुः। द्रोणस्याभिमतेः पत्न्या हर्षशोकभयादयः। प्राणस्योर्जस्वती भार्या सह आयुः पुरोजवः। ध्रुवस्य भार्या धरणिरसूतविविधाः पुरः। अर्कस्य वासना भार्या पुत्रास्तर्षादयः स्मृताः। अग्नेर्भार्या वसोर्धारा पुत्रा द्रविणकादयः। स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः। दोषस्य शर्वरी पुत्रः शिशुमारो हरेः कला। वसोराङ्गिरसी पुत्रो विश्वकर्माकृतिपतिः। ततो मनुश्चाक्षुषो भूद्विश्वे साध्या मनोः सुताः। विभावसो रसूतोषाव्युष्टं रोचिषमातपं पञ्चयामोऽथ भूतानि येन जाग्रति कर्मसु। सरूपासूतभूतस्य भार्या रुद्रांश्च कोटिशः। रैवतोजो भवो भीमो वाम उग्रो वृषाकपिः। अजैकपादहिर्बुद्ध्यो बहुरूपो महानिति। रुद्रस्य पार्षदाश्चान्ये घोरा भूतविनायकाः। प्रजापतेरङ्गिरसस्वधा पत्नी पितॄनथ। अथर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सती। कृशाश्वोर्चिषि भार्यायां धूम्रकेशमजीजनत। धिषणायां वेदशिरो देवलम्बयुनं मनुम्। तार्क्ष्यस्य विनता कद्रुः पतङ्गीयामिनीति च। पतङ्ग्यसूतपतगान् यामिनी शलभानथ। सुपर्णासूतगरुडं साक्षाद्यज्ञेशवाहनं। सूर्यसूतमनूरुञ्च कद्रोर्नागाननेकशः। कृत्तिकादीनि नक्षत्राणीन्दोः पत्न्यस्तु भारत। दक्षशापात् सोनपत्यस्तासु यक्ष्मग्रहार्दितः। पुनः प्रसाद्यतं सोमः कलालेभे क्षयेदिताः।
शृणु नामानि लोकानां मातॄणां शङ्कराणि च अथ कश्यपपत्नीनां यत्प्रसूतमिदं जगत् अदितिर्दितिर्दनुः काष्ठा अरिष्टासुरसा इला मुनिः क्रोधवशाताम्रासुरभिः सरमातिमिः तिमेर्यादो गणा आसन् श्वापदाः सरमासुताः सुरभेर्महिषा गावो ये चान्ये द्विषभा नृप तां राजास्येन गृध्राद्या मुनेरप्सरसाङ्गणाः दन्दशूकादयः सर्पा राजन् क्रोधवशात्मजाः इलाया भूरुहाः सर्वे यातुधानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठायाद्विषभेतराः सुतादनोरेकषष्टिस्तेषां प्राधानिकान् शृणु द्विमूर्धा शम्बरोरिष्टो हयग्रीवो विभावसुः अयोमुखः शङ्कुशिराः स्वर्भानुः कपिलोरुणः पुलोमा वृषपर्वा च एकचक्रोऽनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तिश्च दुर्जयः स्वर्भानोः सुप्रभां कन्यामुवाहनमुचिः किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुतायाश्च चतस्रश्चारुदर्शनाः उपदानवीहयशिरा पुलोमा कालका तथा उपदानवीं हिरण्याक्षः क्रतुर्हयशिरा नृप पुलोमां कालकाञ्च द्वे वैश्वानरसुतेतुकः उपजेमेथ भगवान् कश्यपो ब्रह्मचोदितः पौलोमाः कालकेयाश्च दानवायुद्धशालिनः योः षष्टिसहस्राणि यज्ञघ्नांस्ते पितुः पिता जघानः स्वर्गतो राजन्नेक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां शतञ्चैकमजीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं य उपागतः अथातः श्रूयतां वंशो योदितेरनुपूर्वशः यत्र नारायणो देवस्वांशेनावतरद्विभुः विवस्वानर्यमापोषात् त्वष्टाथ सविता भगः धाता विधाता वरुणो मित्रः शक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासो यत वै मनुं मिथुनं च महाभागायमं देवं यमीन् तथा सैव भूत्वाथ वडवाना सत्यौ सुषुवे भुवि छायाशनैश्चरं लेभे सावर्णिं च मनुन्ततः कन्यां च तपतीं या वै वव्रे संवरणं पतिम् अर्यं नो मातृका पत्नी तयोश्चर्षणयः सुताः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषानपत्यः पिष्टादो भग्नदन्तो भवत्पुरा योऽसौ दक्षाय कुपितं जहास विवृतद्विजः त्वष्टुर्दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं वव्रिरे सुरगणाः स्वश्रियं द्विषतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।